वेदेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलम् प्रदिष्टम् अत्येति तत्सर्वमिदम् विदित्वा योगी परं स्थानमुपैति चाद्यम् इति श्रीभगवद्गीतायाम् श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः वेदेषु यज्ञेषु तपःसु च एव दानु यु्यफल प्रदिष्ट अच्ती इदं विदित्वा योगी परम स्थानं उपैति च आद्यम् वेदेषु यज्ञेषु तपस्सु चैव वेदेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलं दानेषु यत् प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा अत्येति तत्सर्वमिदं विदित्वा योगी परम् स्थानमुपैति चाद्यम् योगी परम् स्थानम् यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलम् प्रदिष्टम् वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलम् प्रदिष्टम् अत्येति तत् विदित्वा योगी परं स्थानमुपैति चात्यम् वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् चैव दानेषु यत् पुण्यफलम् प्रदिष्टम् अत्येति तत् सर्वमिदं विदित्वा योगी परं स्नानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ ्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः